वंदे शंभुमुमापतिं सुरगुरुं वंदे जगत्कारणं वंदे पन्नगभूषणं मृगधरं वंदे पशूनां पतिं वंदे वंदे भक्त जनाश्रयं च वरदं वंदे शिवं शंकरं वंदे भक्त जनाश्रयं च वरदं वंदे शिवं वासुदेव उवाच तत्तः सप्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राप विप्रशी नाम संग्रहमादितः प्राञ्जलिः प्राप विप्रशी नाम संग्रहमादितः उपमन्युवाच ब्रह्म प्रोक्तैः ऋषि प्रोक्तैः वेद वेदांग संभवैः सर्वलोकेषु विख्यातं स्तुत्यं तोष्यामि नामभिः महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यथोक्तैः साधुभिख्यातैः मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यम् सर्वभूतहितं शुभम् श्रुते सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैः तत्परमं ब्रह्म प्रोक्तैः सनातनम् वक्षेः यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयेनं भवं देवं भक्तस्त्वं परमेश्वरं तेन ते श्रावयिष्यामि यत्तद्ब्रह्म सनातनं न शक्यं विस्तरात् कृत्स्नम् वक्तुं सर्वस्य केनचित् युक्तेनापि विभूतेनापि वर्षशतैरपि यस्यादिमध्यमां तानि गम्यं तेन सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणां काक्येन माधव किं तु देवस्य महतः संक्षिप्तार्थपदाक्षरम् शक्तितश्चरितं वक्षे प्रसादात् तस्य धीमतः अप्राप्य तु ततोऽनुज्ञां न शक्यस्तोतुमीश्वरः यदा तेनाभ्यसुज्ञातस्तुतो वै स तदा मया
jagadyone mahatmanah namna kimti samuddesyam vakshama vyaktayonina varadasya varenyasya visvarupasya dhimatah namna kimti samuddesyam Visvarupasya dhimatah Srununamna jayam krishna Yaduktam padmayonina Dasadama sahasrani Yanyaha prapitamah Tani nirmadhya manasa Dadhu grutamibu dhrutam Giresaram yadha Chaturveda samanvitam Prayatnena adhigantavyam Dharyam cha prayatatmana Mangalyam paushtikam chaiva Rakshognam pavanam mahat Idam bhagyaya datamyam Sriddhaya nastikaya cha Nastikaya jitatmane Yascha bhyasuyate devam Karanatmanam isvaram Sakrushna narakam yati Sahapurvai sahatmajaihi Idam dhyanamidam yogamidam Dheyamanuttamam Idam japyamidam jnanam Rahasyamidamuttamam Yam jnatvatyantakale pigacheta paramangatim Pavitram mangalam medhyam Kalyanamidamuttamam Idam brahma pura krutva Sarvaroka pitamaha Sarvastavanam rajatve Divyanam samakalpayat Tada prabhruti chaivaya Ishvarasya mahatmanaha Jagatyamana pujitaha Brahmalokadayam swarge Stavarajovataritaha Yatastandrihi puraprapya Tena tandri kruto bhavete Swargachayvatra bhulokam Tandinahyavataritaha Sarva-mangala-mangalyam Sarva-papa-pranasyanam Nigadishye-mahabaho-stavanam-uttamam-stavam Brahmanam-api-yad-brahma Paranam-api-yad-param Tejasam-api-yad-teja Shanta nama piya shanto Dyuti nama piya dyuti Damta nama piyo damto Dhimata nama piya cha dhihi Deva nama piyo deva
ऋषीणामपि यः कृषिः यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः रुद्राणामपि यो रुद्रः प्रभा प्रभवतामपि योगिनामपि योगी कारणानां च कारणं यतो लोकः सम्भवन्ति यतः पुनः सर्वभूतात्मभूतस्य हरस्यामित तेजसः अष्टोत्तरसहस्रं तु नाम्नां सर्वस्य मे शृणु अष्टोत्तरसहस्रं तु नाम्नां सर्वस्य मे शृणु यच्छ्रुत्वा मनुज व्याघ्र सर्वान् कामानवाप्स्यसि यच्छ्रुत्वा मनुज व्याघ्र सर्वान् कामानवाप्स्यसि इति श्री शिवसहस्रनामस्तोत्र पीठिका समाप्ता। ॐ श्री शिवसहस्रनामस्तोत्रम् ॐ स्थिरः स्थाणुः प्रभुर्भीमः प्रवरो वरदो वरः प्रभुर्भीमः प्रवरो वरदो वरः सर्वात्मा सर्वविख्यात सर्वः सर्वकरो भवः जटी चन्नी शिखण्डी च सर्वाङ्गः सर्वभावनः हरश्च हरिणाक्षश्च सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतश्चाश्वतो ध्रुवः श्मशानवासि भगवन् खचरो गोचरोदनः अभिवाद्यो तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा प्रसादो नीललोहितः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयंभूतो आदिरादिकरो निधिः सहस्राक्षो विशालाक्ष यस्य निः केतुर्ग्रहो ग्रहपतिर्वरः चन्द्रसूर्यस्य निः केतुर्ग्रहो ग्रहपतिर्वरः आदिरन्तो लयः कर्ता मृगबाणार्पणो नघः महातप घोरतप अदीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योज्यो
suvarna reta sarvajna subija bijavanah dasabahustva nimisho nilakantha umapati visvarupa svayam shrestho balaviro balogunah ganakarta ganapati digvasah kamayevacha mantravit paramo mantrah sarva bhava karo harah kamandalu dharo dhambi banahastah kapalava tejas tejas karo nidhihi mushneshi cha subhatrascha budagro vinatastada dirghascha harikeshascha sutidha krishna eva cha srugana rupa siddha ajascha bahurupascha gangadhari kapadhyapi urdhvareta urdhvalinga urdhvasai navasthalah trijati kshiravasascha rudrasenapatirvibhuh ahascha ronaktam Charastigma manyus subarchasah Gajah daityah kalo Lokadhata gunakarah Simha sadula rupascha Vyagracham ambaravrutah Kala yogi mahanadah Sarvakamascha dushpadah निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्भानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पानो नित्यो निहो निरालयः सहस्रहस्तो विजयो व्यवसायो यतं द्रितः अधर्षणो दर्शनात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तदा तेजो बलः मुदितो धो जितो मरः गंभीर घोषो गंभीरो गंभीर बलवाहनः न्यद्रोध रूपो न्यद्रोधः वृक्षकर्ण स्थितिर्विभुः सुतीक्ष्ण दशनश्चैव महाकायो महासनः विश्वक्षेनो हरिर्यज्ञः संयुगपीडवाहनः तीक्ष्णतापश्च हर्यस्वः सहायः कर्मकालवित् विष्णुप्रसादितो यज्ञसमुद्रो बडवामुखः हुतासनसहायश्च प्रशान्तात्मा हुतासनः उग्रतेजा महातेजा जन्यो विजयद्वादवित् ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाला
वैनवे पननीतानि कलिकालकटं कटः नक्षत्रविग्रहमतिः गुणबुद्धिर्लयोगमः प्रजापतिर्विश्वबाहुर्विभाजः सर्वतोमुखः विमोचनस्सुसरणो हिरण्यकवचोद्भवः मृणयो बलचारी च पहिचारी श्रुतस्तदा सर्वतोर्यनिनादी च सर्वतोद्यपरिग्रहः व्याळरूपो गुहामासी ग्रहमालीतरं गवित् त्रिदशः कालदृक्कर्मा सर्वबन्धविमोचनः बन्धनस्य सुरेन्द्राणां युधिशत्रुविनाशनः साङ्ख्यप्रसादो दुर्वासा सर्वसाधु निषेवितः प्रस्कन्दनो विभागज्ञो अतुल्यो यज्ञभागवित् सर्ववासो सर्वचारी दुर्वासा वासवो मनः हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः लोहिताक्षो महाक्षस्य विजयाक्षो विशारदः सङ्ग्रहो निग्रहः कर्ता सर्वचीरनिवासनः मुख्यो मुख्यश्च देहश्च काहणिः सर्वकामदः सर्वकालप्रसादश्च सुबलो बलरूपदृक् सर्वकामप्रदश्चैव सर्वदः सर्वतो मुखः आकाशनिर्विरूपश्च निपातो ह्यवसः खगः रौद्ररूपोऽंशुरादित्यो बहुरश्मिः सुवर्चसि वसुवेगो महावेगो मनोवेगो निशाचरः सर्ववासी श्रियवासी उपदेशकरो करः मुनिरात्मा निरालोकः सम्भग्नश्च सहस्रदः पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः उन्मादो मदनः कामो अश्वद्वार्थकरो यशः वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धसाधकः भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः महासेनो विशाखश्च षष्ठीभावो गवाम्पतिः वज्रहस्तश्च विष्कम्भी चमूस्तम्भन एव च वृत्ता वाचस्पत्यो वाजसनो नित्यमाश्रित पूजितः ब्रह्मचारी लोकचारी सर्वचारी विचारवित् ईशान ईश्वरः कालो निशाचारी पिनाकभृत् निमित्तस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः भगहारी
Yati Stira Dwada Sestrasanascha Dyo Yegno Yagna Samahita Nattam Kalischa Kalascha Makaraha Kala Pujitaha Sagano Ganakarascha Bhutavakana Saradhihi Bhasmasayo Bhasma Gopta Bhasma Bhutastarur Ganaha Lokapalastadhanoko Mahatma Sarva Pujitaha Suklastri Suklaha Sampanna Suchir Bhuta Nishemitaha Asramastaha Kriyavastho Visvakarma Matirvaraha Visalasathastam Roshto Ambujala Sunischalaha Kapilaha Kapise Suklaha Ayuscheiva Paroparaha Visalasathastam Roshto Ambujala Sunischalaha Kapilaha Kapise Suklaha Ayuscheiva Paroparaha Gandharva Yadidistaksha Suvigneya Susaradaha Parasvadhayudo Devo Anukari Subandhavaha Tumbavino Mahakrodha Urdhvareta Jalesayaha Ugro Vamsakaro Vamsa Vamsanado Yanimditaha Sarvangarupo Mayavi Suhrudo Yanilonanaha Bandhano Bandhakartaja Subandhana Vimochanaha Sayagnakari Sakamarihi Mahadamstro Mahayudhaha Bahudha Nindita Selvaha Semkara Semkarodhanaha Amaresha Mahadeva Vishwadeva Surariha Ahirbhujyo Nirabhascha Chekitano Kavistadha Ajayka Pachaka Pali Trisemkurajita Sivaha Dhanvantari Dhuma Ketuhu Kamdo Vaisravanastada Dhata Sekrascha Vishnuscha Mitrastvashta Dhruvodharaha Prabhava Sarvago Vayuhu Yama Savita Ravihi Usham Guscha Vidhata Cha Maam Dhata Bhuta Bhavanaha Vibhurvanna Vibhavi Cha Sarvakama Gunavaha Padmanabha Mahagarbhaha Chandravatra Ninonalaha Balavamschopasyantascha Puranaha Punyachyam Chari Kuru Karta Kuru Vasi Kuru Bhuto Gunaushadaha Sarvasayo Darbhachari Sarveshan Praninam Patihi Deva Deva Sutha Sakta Sadasat Sarvaratna Vite Kailasa Giri Vasi Cha Himavat Giri Samsrayaha Kulahari Kulakarta Bahuvidyo Bahupradaha Vanijo Vardhaki Vruksho Vakulas Chandana Chadaha Saragriva Mahajatruralonascha Mahaushadaha Siddhardhakani Siddhardaha Chemdo
Simhanada Simhadastraha Simhaga Simhavahana Prabhavatma Jalat Kalaha Kalo Lokahitas Karuhu Sarangona Vachakrangaha Ketu Mali Sabhavanaha Bhutanayo Bhutapati Ahoratramanangitaha Vahita Sarva Bhutana Nilayascha Vibhurbhavaha Amoghas Samyatohyasmo Bhojanaha Pranadharanaha Dhrutiman Matiman Dakshaha Setrutascha Yogadhivaha Gopali Gopatir Gramo Gocharma Vasano Harihi Hiranyabahuscha Tadha Guhapalaha Pravesekaha Prakrushtarir Mahaharsho Jitakamo Jitimdriyaha Gandha Subhasascha tapasakto radirnaraha Mahagito mahamrutyo apsarogana sevitaha Mahaketur mahadhatur maikasanucharascharaha Avedaniya adesaha sarvagandha sukhavaha Toranastarano vataha Paradhipati khecharaha Samyogo vardhano vruddho Ativruddho gunadhikaha Nityatma sahayascha Devasurapati patihi Yuktascha yuktabahuscha Devo Divisu Parvana Ashadascha Sushadascha Dhruvodha Harino Haraha Vapura Vartamanebhyo Vasusreshtha Mahapadha Sirohari Vimarsascha Sarvalakshana Lakshitaha Akshascha Radayogi cha Sarvayogi Mahabalaha Samamnaya Samamnaya Tirtha Devo Maharadha Nirjivo Jivano Mantraha Subhaksho Bahukarkasaha Ratna Prabhuto Raktango Maharnava Nipanavite Moolam Vishalohyamruto Vyakta Vyaktastaponidhihi Arohano Dhirohascha Siladhari Mahayasaha Sienakalpo Mahakalpo Yogo Yoga Karo Harihi Yuga Rupo Maharupo Mahanagaha Novadhaha Nyaya Nirvapanaha Padaha Pandito Hyachalopamaha Bahumano Mahamalaha Sasi Harisulochanaha Vistaro Lavanaha Kupastri Yugasya Phalodayaha Trinetrascha Vishannambho Manividdho Jatadharaha Bimdur Visargasubhukaha Sarasarvayudha Sahaha Nivedana Sukhajataha Sugandharo Mahadhanuhu Gandhapali cha Bhagavan Uttana Sarvakarmanam
मम धानो बहुलो वायुः सकलः सर्वलोचनः तलस्तालः करस्थाली ऊर्ध्वसंहरणो महा क्षत्रं सुक्षत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः ककुभो वज्री शतजिह्वसहस्रपात् सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रं त्रिककुं मन्त्रः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्डविनिर्मात्मा शतघ्नी पाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मा ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपदैकात्मा तिग्मतेजा स्वयम्भुवः ऊर्ध्वगात्मा पशुपतिः अन्तरात्मा मनोजवः चन्दनी पद्मनादाग्रः सुरभ्युत्तरणो नरः कर्णिकारमहास्रग्मी नीलमौळिः पिनाकभृते उमापते उमाकान्तो जाह्नवी धृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहाश्वनः महाप्रसादो दमनः जत्रुः श्वेतपिङ्गळः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृते सर्वपार्श्वमुखस्त्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यर्षिः वसुरादित्यो विवस्वान् सवितामृतः व्यासः सुसंक्षेपो विस्तरः पर्ययो नरः ऋतुः संवत्सरो मासः पक्षः संख्या समापनः कला काष्ठालवामात्रा मुहूर्ताः क्षपाः क्षणाः विश्वक्षेत्रं प्रजाबीजम् लिङ्गमाद्यः सुनिर्गमः सदसद्व्यक्तमव्यक्तं पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् निर्वाणम् आह्लादनं चैव ब्रह्मलोकः परागतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षिः देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः
sarva deva mayochim kyo devatatma atma sambhavah udbhitri vikramo vaidyo virajo nirajo marah yidyo hastishvaro vyagro devasimho narashabah vibudho सर्वदेवस्तपोमयः सुयुक्तस्थोभनो वज्री प्रासानां प्रभवो व्ययः गुहः कान्तो निजसर्गः पवित्रं सर्वपावनः श्रृङ्गी श्रृङ्गप्रियो बभ्रुराजराजो निरामयः अभिराम सुरगणो विराम सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः तावराणां पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थसिद्धभूतार्थो चिन्त्यः सुचिः व्रताधिपः परं ब्रह्मा भक्तानुग्रहकारकः विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत् इति उत्तरपीठिका यथा प्रधानं भगवान् इति भक्त्या स्तुतो मया यं न ब्रह्मादयो देवा विदुस्तत्त्वेन नर्षयः स्तोतं यमर्च्यं वन्द्यं च तत्प्रोष्यति जगत्पतितं भक्त्या त्वेवं पुरस्कृत्य मयो यज्ञपतिर्विभुः ततोऽभ्यनुज्ञा सम्प्राप्य स्तुतो मतिमताम्बरः शिवमेभिः स्तुवन् देवं नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भूतः प्राप्नोत्यात्मानमात्मना एतदि परमं ब्रह्मपरं ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्पराः स्तूयमानो महादेवः स्तुत्यते नियतात्मभिः भक्तानुकम्पी भगवानात्मसंस्थाकरो विभुः तदैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिका श्रद्धधानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यनन्नमीशानां परं देवं सनातनम् कर्मणा मनसा वाचा भावेनामिततेजसः शयाना जाग्रमाणश्च प्रजन्नुपविशस्तदा उन्मिषन्निमिषश्चैव चिन्तयन्तः पुनः पुनः शृण्वतः श्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्तः स्तूयमानश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तोर्विगतपापस्य भवे भक्तिः प्रजायते उत्पन्ना
cha bhave bhakti hi ananya sarva bhavatah bhavinah karanam chasya sarva muktasya sarvada yetad deveshu dushprapam manushyeshu nalabhyate nirvighna nirmala rudre bhakti ramya vicharini tasyaiva cha prasadena bhakti rutpadyate nruna yena yanti param siddhim tad bhavagata chetasah ye sarva bhavanugatah prapadyante maheshwaram prapannavaschano devas samsarat tam samudharet evamanye vikunvanti deva samsara mochanam manushyanam rute devam nanya shakti stapo balam iti tenendra kalpenah bhagavan sadasatpatih krutivasa stutah krishna tandina subhabuddhina stavametam bhagavato brahma svayamadharayat giyate cha sabuddheta brahma shankara sannidhau idam punyam pavitram cha sarvada papanasenam yogadam mokshadam chaiva svargadam toshadam tadha yeva metat patham teya yeka bhaktya tu shankare gatim tadha stavametam prayatnena sada rudrasya sannidhau abjamekam charet bhaktah prapnuyadikhitam phalam yetadrahasyam paramam brahmano hrudi samsthitam brahma मृत्युः प्रोवाच रुद्रेभ्यो रुद्रेभ्यस्तं निवागमत् महता तपसा प्राप्तं तंडिना ब्रह्मसद्मने तंडिः प्रोवाच शुक्राय गौतमाय च भार्गवः वैवस्वताय मनवे गौतमः प्राह माधव नारायणाय साध्याय समाधिष्ठाय धीमते यमाय प्राह भगवान् साध्यो नारायणोच्युतः नाचिकेताय भगवान् अहवैवस्वतो यमः मार्कण्डेयाय वार्षेया नाचिकेतोभ्य भाषतः मार्कण्डेया मया प्राप्तो नियमेन जनार्दनः तवाप्यहममित्रघ्नस्तवं दद्याम्य विश्रुतं स्वर्गमारोग्यमायुष्यं धन्यं वीरेण सम्मितम् दानवा यक्ष राक्षसाः पिशाचाया तु धानवा गुह्यका भुजगापि यः पठेत शुचिः पार्थ ब्रह्मचारी जितेन्द्रियः
abhagnayogo varshyanto so swamedha phalam labhete abhagnayogo varshyanto so swamedha phalam labhete so swamedha phalam labhete.